नमस्सर्वेभ्यः सुप्रभातं च। अथ भारतीये नाट्यशास्त्रे वैशिकं नाम त्रयोविंशतितम अध्यायं शृणुमः। विशेषयेत् कला सर्वा यस्मात् तस्मात् तु वैशिकः वेषोपचारे साधुर्वा वैशिकः परिकीर्तितः यो हि सर्वकलोपेतः सर्वशिल्पविचक्षणः स्त्रीचित्तग्रहणाभिज्ञो वैशिकः स भवेत् पुमान् गुणास्तस्य तु विज्ञेया स्वशरीरसमुत्थिता आहार्या सहजाश्चैव त्रयस्त्रिंशत् समासतः शास्त्रविच्छिल्पसम्पन्नो रूपवान् प्रियदर्शनः विक्रान्तो धृतिमांश्चैव वयोवेशकुलान्वितः सुरभिर्मधुरस्त्यागी सहिष्णुरविकथनः अशङ्गितः प्रियाभाषी चतुरः सुभगः शुचिः कामोपचारकुशलो दक्षिणो देशकालवित् अदीनवाक्यः स्मितवाग्वा वाग्मी दक्षः प्रियं वदत् अलुब्धः संविभागी च श्रद्धधानो दृढव्रतः गम्यासु चाप्यविस्रम्भी मानी चैव स वैशिकः अनुरक्तः शुचिर्दक्षो दक्षिणः प्रतिपत्तिमान् भवेश्चित्राभिधायी च वयस्यस्तस्य षड्गुणाः विज्ञानगुणसम्पन्ना कथिनी लिङ्गिनी तथा प्रातिवेश्या सखी दासी कुमारी कारुशिल्पिनी धात्री पाषण्डिनी चैव दूत्यस्त्वईक्षणिका तथा प्रोत्साहनेषु कुशला मधुरकथा दक्षिणा च कलाज्ञा लठः संवृतमन्त्रा दूती त्वेभिर्गुणैः कार्या तया प्रोत्साहनं कार्यं नानादर्शितकारणं यथोक्तकथनं चैव तथा भावप्रदर्शनं न जडं रूपसम्पन्नं नार्थवन्तं न चातुरं दूतं वाप्यथवा दूतीं बुधः कुर्यात् कदाचन कुलभोगधनाधिक्ये कृत्वाधिकविकथनं दूती निवेदयेत् कामम् अर्थांश्चैवानुवर्णयेत् नवकामप्रवृत्ताया क्रुद्धाया वापि सङ्गमः नानोपाये प्रकर्तव्यो दूत्या हि पुरुषाश्रयः उत्सवे रात्रिसञ्चार उद्याने ज्ञातवेश्मनि धात्री गृहे सखी गेहे तथा चैव निमन्त्रणे व्याथितव्यपदेशेन शून्यागारसमाश्रये कार्यसमागमो नृणां स्त्रीभिः प्रथमसङ्गमे एवं समागमं कृत्वा नानोपायविधानजम् अनुरक्तां विरक्तां वा चिह्नैः समुपलक्षयेत् स्वभावभावादिशयेत् या नारी मदनार्तिता कार्योत्यद् अनिभृतां लीलां ज्ञेया सा मदनातुरा सखी मध्ये गुणान् ब्रूते स्वधनं प्रददाति च सम्पूजयति मित्राणि द्वेष्टि शत्रुजनं तथा समागमे सखीनां या हृष्टा भवति चाधिकं तुष्यत्यस्य कथाभिस्तु सस्नेहं च निरीक्षते सुप्ते च पश्चात् स्वपिति चुम्बिता प्रतिचुम्बते उत्तिष्ठत्यपि पूर्वं च तथा क्लेशसहापि च उत्सवे मुदिताया च व्यसनेया च दुःखिता एवं विधेर्गुणैर्युक्ता यानुरक्ता तु सा भवेत् विरक्तायास्तु लिङ्गानि चुम्बिदास्यं प्रमार्जति
अनिष्टां च कथां ब्रूते प्रियमुक्तापि कुप्यते प्रद्वेष्टि चास्य मित्राणि भजतेरिजनं तथा शेदे पराङ्मुखी चापि शयने पूर्वशायिनी सुमहत्युपकारेऽपि न तोषमुपयाति च क्लेशं न सहते चापि तथा कुप्यत्यकारणात् यास्यादेवं प्रकारात् तु विरक्तां तां विनिर्दिशेत् हृदयग्रहणानि स्युत् यस्य व्यापारचेष्टितम् अर्थप्रदर्शनं चैव तथा सद्भावदर्शनम् अर्थोपन्यास एवं स्यात् अर्थदानं तथैव च व्याजात्यागोधनिकटात् भावोपक्षेप एव च दारिद्र्यात् व्याधितो दुःखात् पारुष्यात् दुःश्रवात् तथा प्रवासगमनादेव मत्तिलोभादतिक्रमात् अतिवेलागमत्वाच्च तथा विप्रियसेवनात् एभिः स्त्रीपुरुषो वापि कारणैस्तु विरज्यते भावग्राहीणि नारीणां कार्याणि मदनाश्रये तुष्टिमेति यथा नारी प्राप्यते पुरुषैरथ लुब्धामर्थप्रदानेन कलाज्ञानेन पण्डितां चतुरां लठहत्वेन ह्यनुवृत्त्या च मानिनीं पुरुषद्वेषिणीमिष्टे कथायोगैरुपक्रमैः उपक्रीडनकैर्बालां भीरुमाश्वासनेन च गर्वितां नीचसेवाभिरुदात्तां शिल्पदर्शनैः सर्वासामेव नारीणां त्रिविधा प्रकृतिस्मृता उत्तमा मध्यमा चैव तृतीया चाधमा स्मृता या विप्रियेऽपि तिष्ठन्तं प्रियं वदति न प्रियं न दीर्घरोषा च तथा कलासुच्च विचक्षणा शीलशोभाकुलाधिक्यैः पुरुषैर्या च काम्यते कुशला कामतन्त्रेषु दक्षिणारूपशालिनी गृह्णादिकारणाद्रोषं विगतेर्ष्या ब्रवीति च कार्यकालविशेषज्ञा सुभगा सा स्मृतोत्तमा पुरुषैः काम्यते या तु तथा कामयते च तान् कामोपचारकुशला प्रतिपक्षाभ्यसूयिनी ईर्ष्यादुराचया निभृता क्षणक्रोधादिगर्विता क्षणप्रसादाया चैव सा नारी मध्यमा स्मृता अस्थाने कोपनाया तु दुःशीला चातिमानिनी चपला परुषा चैव दीर्घरोषाधमा स्मृता सर्वासां नारीणां यौवनभेदा स्मृतास्तु चत्वारः नेपथ्यरूपचेष्टा गुणैस्तु शृङ्गारमासाद्य पीनोरुगण्डजघनाधरस्तनं कर्कशं रतिमनोज्ञं शृङ्गारसमुत्साहं प्रथमं तद्यौवनं ज्ञेयं गात्रं पूर्णावयवं पीनौ च पयोधरौ नतं मध्यं कामस्य सारभूतं यौवनमेतद्वितीयां तु सर्वश्रीसंयुक्तं रतिकरणोत्पादनं रतिकराढ्यं कामाप्यायितशोभं यौवनमेतत्तृतीयं तु नवयौवनेऽपि तीते तथा द्वितीये तृतीयके वापि शृङ्गारशत्रुभूतं यौवनमेतच्चतुर्थं तु अम्लानगण्डजघनाधरस्तनं किञ्चिदूनलावण्यं कामे मन्दोत्साहं यौवनमेतच्चतुर्थं तु नात्यर्थं क्लेशसः न कुप्यति तथा न हृष्यति स्त्रीभ्यः सौम्यगुणेष्वसक्ता नारी नवयौवना ज्ञेया किञ्चित् करोति मानं किञ्चित् क्रोधं च मत्सरं चैव
क्रोधे च भवति तूष्णीं यौवनभेदे द्वितीये तु रतिसंभोगे दक्षा प्रतिपक्षासूयिनी रतिगुणाढ्या अनिभृतगर्भितचेष्टा नारी ज्ञेया तृतीये तु चित्तग्रहणसमर्था कामाभिज्ञाप्य मत्सरोपेता अविरहितमिच्छति सदा पुरुषं नारी चतुर्थे तु यौवनभेदास्त्वेते विज्ञेया नाटकेषु चत्वारः पुनरेवत्तु पुरुषगुणान् कामिततन्त्रे प्रवक्ष्यामि चतुरोत्तमौ तु मध्यस्तथाधमः सम्प्रवृत्तगश्चैव स्त्रीसम्प्रयोगविषये ज्ञेया पुरुषास्त्वमी पञ्च समदुःखक्लेशसः प्रणयक्रोधप्रसादने कुशलः रत्युपचारे निपुणो दक्षश्चतुरश्च बोधव्यः यो विप्रियं न कुरुते नार्या किञ्चित् विरागसञ्जननम् अज्ञातहृदयतत्त्वः स्मृतिमान् धृतिमान् स तु ज्येष्ठः मधुरस्त्यागी रागं नयति च मदनस्य चापि वशमेति अवमानितश्च नार्या विरज्यते चोत्तमः स पुमान् सर्वार्थैर्मध्यस्थो भावग्रहणं करोति यो नार्याः कञ्चित् दोषं दृष्ट्वा विरज्यते मध्यमः पुरुषः काले दाता ह्यवमानितोऽपि न क्रोधमतितरामेति दृष्ट्वा व्यलीकमात्रं विरज्यते मध्यमोऽयमपि अवमानितोऽपि नार्या निर्लज्जतयाभ्युपैत्य विकृतास्य अन्यनरं सङ्क्रान्तां स्नेहपरावृत्तभावश्च अभिनवकृते व्यलीके प्रत्यक्षं रज्यते दृढतरं यः मित्रैर्निवार्यमाणो विज्ञेयः सोऽधमः पुरुषः अवगणितभयामर्शो मूर्खप्रकृतिः प्रहृष्टभावश्च एकान्तदृढग्राही निर्लज्जः कामतन्त्रेषु रतिकलहसम्प्रहारेषु अकर्कशः क्रीडनीयगः स्त्रीणाम् एवं विधो विधिज्ञैर्विज्ञेयः सम्प्रवृत्तस्तु नानाशीला स्त्रियो ज्ञेया गूढार्थः हृदयाश्च ताः विज्ञायत्तु यथा सत्त्वम् उपसर्पेतु ता बुधः भावाभावो विदित्वाथ तत्र तैस्तैरुपक्रमैः पुमानुपचरेन्नारीं कामशास्त्रं समीक्ष्यतो साम चैव प्रदानं च भेदो दण्डस्तथैव च उपेक्षा चैव कर्तव्या नारीणां विषयं प्रति तवास्मि मम चैवासि दासोऽहं त्वं च मे प्रिया आत्मोपक्षेपणकृतं यत्तत्सामीति कीर्तितं काले काले प्रदातव्यं धनं विभवमात्रया यन्निमित्तान्तरकृतं प्रदानं नाम तत्स्मृतं भेदस्यात् तत्प्रियस्येह सोपायं दोषदर्शनं बन्धनं ताडनं चापि दण्ड इत्यभिधीयते मध्यस्थामानयेत् साम्ना लुब्धामर्थप्रदानतः अन्यावबद्धभावां च भेदेन प्रतिपादयेत् दुष्टाचारे समारब्धे त्वन्यभावे समुत्थिते दण्डः पातयितव्यस्तु मृदुताडनबन्धनैः सामादीनां प्रयोगे तु परिक्षीणे यथाक्रमं न स्याद्याच्च समापन्ना तामुपेक्षेत बुद्धिमान् मुखरागेण नेत्राभ्यां विज्ञेयो भावचेष्टितैः
द्वेष्यो वापि प्रियो वापि मध्यस्थो वापि योषिताम् अर्थहेतोस्तु वेश्यानां प्रियो वा यदि वा प्रियः गम्य एव नरो नित्यं मुक्त्वा दिव्यनृपस्त्रियः द्वेष्यं तु प्रियमित्याहुः प्रियं प्रियतरं तथा सुशीलमिति दुःशीलं गुणाढ्यमिति निर्गुणं प्रहसन्ति च नेत्राभ्यां यं दृष्टोत्फुल्लतारका प्रसन्नमुखरागा च लक्ष्यते भावरूपणैः उपचारफलत्वाच्च विप्रलम्भात् तथैव च तासु निष्पद्यते कामः काष्ठदग्निविबुद्धितः योषितामुपचारोऽयं यथोक्तो वैशिकाश्रयः कार्यः प्रकरणैः सम्यक् यथा योगं च नाटके एवं वेश्योपचारोऽयं तज्ञैः कार्यो द्विजोत्तमाः अत ऊर्ध्वं प्रवक्ष्यामि चित्रस्याभिनयं प्रति इति भारतीये नाट्यशास्त्रे वैशिकं नाम 23तमः अध्यायः समाप्तः। धन्यवादः।